नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये सम्पूर्ण मद्यपरिवर्तननियमम् आयाति। विवाह पर्यटन सम्मेलनानां प्रोत्साहनार्थं समस्त आङ्ग्लेय मासानां प्रथमदिनेषु मद्यविक्रयस्य उपभोगस्य च अनुमतिं ददाति स्म। एतदर्थं विदेशमद्यनियमस्य भेदगतिं च सर्वकारः कृतवान् अस्ति। इतः परम् आङ्ग्लेयमासस्य प्रथमदिनं ड्रै डे इति नाम्ना मद्यस्य विक्रयम् उपभोगं च न आसीत्। मद्यपानां कृते नियमोऽयम् आश्वासकरमिति कथ्यते। अस्य वित्तवर्षस्य आरम्भे रिलयन्स् इण्डस्ट्रीस् सङ्घः अत्यन्तं लाभे एव तिष्ठति। अतीतवर्षात् अपेक्षया अस्मिन् वर्षे 8.1% लाभवर्धनं प्रकटत् अस्ति। रिलयन्स् इण्डस्ट्रीस् सङ्घस्य चरित्रे अत्युन्नतलाभवर्षवर्धना भवत्येषा। आहत्य आये 6.5% वर्धनां च रेखाङ्कितः अस्ति। पेण्टिङ्ग् मेखलायाः वर्धित आवश्यकता एव रिलयन्स् इण्डस्ट्रीस् मूल्यस्य पुरोगतेः कारणमिति ज्ञायते। धन्यवादः।